हरि ओं नमस्कारः मित्राणि। अद्य मम पितॄणां विवाहवार्षिकोत्सवः अस्ति। अस्माकं गृहे यत्किमपि शुभकार्यं भवतु देवयज्ञं कुर्मः। अद्य पितॄणाम् आयुरारोग्यार्थं धर्मार्थकाममोक्षार्थं लोककल्याणार्थं दीर्घायुनिमित्तं च वयं देवयज्ञम् आचरितवन्तः। यतः यज्ञो वै श्रेष्ठतमं कर्म इत्युच्यते, जानन्ति खलु? अतः अनेन अनुष्ठानेन वयं सर्वेऽपि सन्तुष्टाः। तदनन्तरं माता पितुः आशीर्वादं स्वीकृतवती। तदनन्तरम् अहं मम अनुजा च पितॄणाम् आशीर्वादं स्वीकृतवत्यौ। अद्य विवाहवार्षिकोत्सवः इत्यतः अहं स्वहस्ताभ्याम् एकं मधुरं निर्मितवती। तदेव अत्र तयोः कृते भोजितवत्यौ। एवं च अस्माकं दिनं